ॐ आनन्दरूपिणीं देवीं जगदानन्दकारिणीं सृष्टिस्थित्यन्तरूपां तां स्तौमि लक्ष्मीं हरे हरेशुभां सत्त्वोद्रेकप्रकाशेन जयज्योतिस्तवमुत्तमं स्वप्रकाशं जगद्धाम तत्तवांशं महेश्वरी रजोगुणातिरेकेण यत्कामस्य प्रकाशनं रागस्वरूपमध्यस्तं तन्तेषांशं जगन्मये तमोगुणातिरेकेण यद्यन्मोहप्रकाशनम् आच्छादनं चेतनानां तत्ते चांशांश गोचरम् परा शुद्धा निर्मला लोकमोहिनी त्वं त्रिरूपात्रयी कीर्तिर्वार्तास्य जगतो गतिः बिभर्ति माधव धात्रीं यथा मूर्त्या निजोत्थया सा मूर्तिस्तव सर्वेषां जगतामुपकारिणी महानुभावा त्वं विश्वशक्तिः सूक्ष्मा पराजिता यद्दुर्वाधो निरो व्यज्यते पवनः परं तज्योतिस्तव मात्रार्थे सात्विकं भव सम्मतं यद्योगिनो निरालम्बं निष्फलं निर्मलं परम् आलम्बयन्ति तत्तत्त्वं त्वदन्तर्गोचरन्तु त या प्रसिद्धा च कूटस्था सुप्रसिद्धाति निर्मला साज्ञाप्ति स्वनिष्प्रपञ्चा प्रपञ्चापि प्रकाशिका त्वं विद्या त्वमविद्या च त्वमालम्बा निराश्रया प्रपञ्चरूपा जगता मादिशक्तिस्त्वमेश्वरी ब्रह्मकण्ठालया शुद्धा वाग्वाणी या प्रगीयते वेदप्रकाशन परा सा त्वं विश्वप्रकाशिनी त्वमग्निस्त्वं तथा स्वाहा त्वं स्वधा पितृभिः सह त्वं नभस्त्वं कालरूपा त्वं काष्ठा त्वं बहिः स्थिता त्वमचिन्त्या त्वमव्यक्ता तथा निर्देश्यरूपिणी त्वं कालरात्रिस्त्वं शान्ता त्वमेव प्रकृतिः परा यस्याः संसारलोकानां परित्राणायब्दहि रूपं जानन्ति धात्राध्यास्तत्वां ज्ञास्यन्ति के परां प्रसीदभक् भगवत्यम्ब प्रसीद घोररूपे त्वं जगन्मयी नमोऽस्तु ते ॐ आनन्दरूपिणीं देवीं जगदानन्दकारिणीं सृष्टिस्थित्यन्तरूपां तां स्तौमि लक्ष्मीं हरे शुभा सत्त्वोद्रेकप्रकाशेन यज्योतिस्तवमुत्तमं स्वप्रकाशं जगद्धाम तत्तवांशं महेश्वरी रजोगुणातिरेकेण यत्कामस्य प्रकाशनं रागस्वरूपं मध्यस्थं तन्तेषांशं जगन्मये तमोगुणातिरेकेण यद्यन्मोहप्रकाशनम् आच्छादनं चेतनानां तत्ते चांशांश गोचरम् परा शुद्धा निर्मला लोकमोहिनी त्वं त्रिरूपात्रयीकीर्तिर्वार्तास्य जगतो गतिः बिभर्ति माधव धात्रीं यथा मूर्त्या निजोत्थया सा मूर्तिस्तव सर्वेषां जगतामुपकारिणी महानुभावा त्वं विश्वशक्तिः सूक्ष्मा पराजिता यद्दुर्बाधो निरोध ेन व्यज्यते पवनः परं मात्रार्थे सात्विकं भव सम्मतं यद्योगिनो निरालम्बं निष्फलं निर्मलं परम् आलम्बयन्ति तत्तत्त्वं त्वदन्तर्गोचरन्तु त या प्रसिद्धा च कूटस्था सुप्रसिद्धा निर्मला सा ज्ञाप्ति स्वनिष्प्रपञ्चा प्रपञ्चापि प्रकाशिका त्वं विद्या त्वमविद्या च त्वमालम्बा निराश्रया प्रपञ्चरूपा जगता मादिशक्ति त्वमेश्वरी ब्रह्मकण्ठालया शुद्धा वाग्वाणी या प्रगीयते वेदप्रकाशन सा त्वं विश्वप्रकाशिनी त्वमग्निस्त्वं तथा स्वाहा त्वं स्वधा पितृभिः सह त्वं नभस्त्वं कालरूपा त्वम् काष्ठा त्वं बहिः स्थिता त्वमचिन्त्या त्वमव्यक्ता तथा निर्देश्यरूपिणी त्वं कालरात्रि स्वं शान्ता त्वमेव प्रकृतिः परा यस्याः संसारलोकानां परित्राणाय रूपं जानन्ति धात्राध्यास्तत्त्वां ज्ञास्यन्ति के परां योगरूपिणी प्रसीद घोररूपे त्वं जगन्मयी नमोऽस्तु ॐ आनन्दरूपिणीं देवीं जगदानन्दकारिणीं सृष्टिस्थित्यन्तरूपां तां स्तौम्य लक्ष्मीं हरेशुभां सत्त्वोद्रेकप्रकाशेन यज्योतिस्तवमुत्तमं स्वप्रकाशं जगद्धाम तत्तवांशं महेश्वरी रजोगुणातिरेकेण यत्कामस्य प्रकाशनं रागस्वरूपं मध्यस्थम् तन्तेशांशं जगन्मये तमो गुणातिरेकेण यद्यन्मोह यद्यन्मोहप्रकाशनम् आच्छादनं चेतनानां तत्तेशांशांश गोचरं परापरात्मिका शुद्धा निर्मलालोकमोहिनी त्वं त्रिरूपात्रयीकीर्तिर्वार्तास्य जगतो गतिः बिभर्ति माधो धात्रीं यथा मूर्त्या निजोत्थया सा मूर्तिस्तव सर्वेषां जगतामुपकारिणी महानुभावा त्वं विश्व शक्ति सूक्ष्मा पराजिता यद्दुर्ध्वाधो निरोधेन व्यज्यते पवनः परं तज्ज्योतिस्तव मात्रार्थे सात्विकं भव सम्मतं यद्योगिनो निरालम्बं निष्फलं निर्मलं परम् आलम्बयन्ति तत्तत्त्वं त्वदन्तर्गोचरन्तु त या प्रसिद्धा च कूटस्था सुप्रसिद्धाति निर्मला साज्ञाप्ति स्वनिष्प्रपञ्चा प्रपञ्चापि प्रकाशिका त्वं विद्या त्वमविद्या च त्वमालम्बा निराश्रया प्रपञ्चरूपा जगतामादिशक्तिस्त्वमेश्वरी ब्रह्मकण्ठालया शुद्धा वाग्वाणी या प्रगीयते वेदप्रकाशन परा सा त्वं विश्वप्रकाशिनी त्वमग्निस्त्वं तथा स्वाहा त्वं स्वधा पितृभिः सह त्वं नभस्त्वं कालरूपा त्वं काष्ठा त्वं बहिः स्थिता त्वमचिन्त्या त्वमव्यक्ता तथा निर्देश्यरूपिणी त्वं कालरात्रिस्त्वं शान्ता त्वमेव प्रकृतिः परा यस्याः संसारलोकानां परित्राणायब्दहि रूपं जानन्ति धात्राध्यास्तत्वां ज्ञास्यन्ति के परां प्रसीदभक् भगवत्यम्ब प्रसीद घोररूपे त्वं जगन्मयी नमोऽस्तु ते ॐ आनन्दरूपिणीं देवीं जगदानन्दकारिणीं सृष्टिस्थित्यन्तरूपां तां स्तौम्य लक्ष्मीं हरे शुभा सत्त्वोद्रेकप्रकाशेन ज्योतिस्तवमुत्तमं स्वप्रकाशं जगद्धाम तत्तवांशं महेश्वरी रजोगुणातिरेकेण यत्कामस्य प्रकाशनं रागस्वरूपं मध्यस्थं तन्तेषांशं जगन्मये तमोगुणातिरेकेण यद्यन्मोहप्रकाशनम् आच्छादनं चेतनानां तत्ते चांशांश गोचरम् परा शुद्धा निर्मला लोकमोहिनी त्वं त्रिरूपात्रयी कीर्तिर्वार्तास्य जगतो गतिः बिभर्ति माधव धात्रीं यथा मूर्त्या निजोत्थया सा मूर्तिस्तव सर्वेषां जगतामुपकारिणी महानुभावा त्वं विश्वशक्तिः सूक्ष्मा पराजिता यद्दुर्वाधो निरो व्यज्यते पवनः परं मात्रार्थे सात्विकं भव सम्मतं यद्योगिनो निरालम्बं निष्फलं निर्मलं परम् आलम्बयन्ति तत्तत्त्वं त्वदन्तर्गोचरन्तु त या प्रसिद्धा च कूटस्था सुप्रसिद्धा निर्मला सा ज्ञाप्ति स्वनिष्प्रपञ्चा प्रपञ्चापि प्रकाशिका त्वं विद्या त्वमविद्या च त्वमालम्बा निराश्रया प्रपञ्च जगता मादिशक्तिस्त्वमेश्वरी ब्रह्मकण्ठालया शुद्धा वाग्वाणी या प्रगीयते वेदप्रकाशन परा सा त्वं विश्वप्रकाशिनी त्वमग्निस्त्वं तथा स्वाहा त्वं स्वधा पितृभिः सह त्वं नभस्त्वं कालरूपा त्वम् काष्ठा त्वं बहिः स्थिता त्वमचिन्त्या त्वमव्यक्ता तथा निर्देश्यरूपिणी त्वं कालरात्रि स्वं शान्ता त्वमेव प्रकृतिः परा यस्याः संसारलोकानां परित्राणाय रूपं जानन्ति धात्राध्यास्तत्त्वां ज्ञास्यन्ति के परां योगरूपिणी प्रसीद घोररूपे त्वं जगन्मयी नमोऽस्तु